ॐ नमश्चण्डिकाय। अथ चतुर्थो अध्याय ध्यानम्। ॐ कालब्राह्मण कटाक्ष देवी कुलवर्धन मौली बन्धेदु रेखां शङ्खं च कृपानं त्रिशिखमपि करे वहन्तीं त्रिनेतां श्रीस्कन्दादिरूढं त्रिभुवनक्षं तेषां पूजन्तीं जाये दुर्गाध्याख्यां त्रिदश पर्यतां सेविकां सिद्धिकामे। ॐ ऋषिर्वाच शक्राद्य सुर्गणं यतिथि वीर्य तस्मिन् आत्मनि सौरवलोच देव्यातं कुस्तुमी प्रंत नल रुधांच वाग्वी सहस फुलकोट चारुदया देव्या याद तद्वि इदं जगतात्मि शक्तं विशेष देवगण शक्ति समूह मूर्तं ताम अमितां क्षीरदेव पूजन भक्त्यानता अस्मविद्वान् सुवाणी शाना यसा पवामतुलं भगवान अंते ब्रह्मा नाही भक्तिमलं बलं चषा चंडिका क्षीर जगत परिपालनाय नाशा च शुभस्य भयस्य मतिं करोति या श्री स्वयं सुकृष्ण परमेश्वर लक्ष्मी पापात्म कृज्ञान विवेक बुद्धि सदां सदां तेजं प्रभास प्रभास लज्जा तां तां नत अस्मा परिपाला जयि विष्णु नियामक रूपं चिन्त्यमेतत् किं चातिर्गे सुरक्षाकारी देवी किं चावेषु चरितानि तावद्भूतानि सर्वेषु देवीषु देवगणादिकेषु हेतु समस्त जगतं त्रिगुणापि दोषं जायेषु हरिहरादिव्यक्त्यभावा सर्वास्मिन् किल्मिदं जगदं भूतं व्याकृता परमा प्रकृति स्तोमाद्या यस्या समस्त सूता समुदिरणेन प्रीतिं प्रयाति सकलेषु मखेषु देवेषु स्वासुभक्तिगणस्य तृप्तिहेतुरुपायि स त्वमेव जनः सदा च या मुख्यहेतु विचिन्त्य महावरया त्वं यशस्सुन्देन्दु तत्सारमर्थार्धवीर्मुनिः समस्त दोष विजाशिषा भगवती परमा ही देवी शब्दात्मिका सुवीर गुसानं विधानं मुद्गि उतगमि पाद तस्मानं देवी त्रयी भगवती भवभावना पाता सब जगतं परमार्थ यंत्री मेधावी देवी विदिता शास्त्र सारा दुर्गा सुदूर भाव सागर नाशंगा श्री कायत की हृदय कृत दिवासा गौरी त्वमेव शशि मौली कृत प्रतीशा उषा समा सम्मलं परिपूर्ण चंदा बिंबानुकारी कनकोत्म कांति कांता अद्भुतं प्रहित मातृषा तथापि वक्तं लोके शासा महिषासुरेण दृष्ट्वा देवी कुपितं भ्रुकुटिक्राल मुद्रा अंशांशदृश्छवि अयं सद्य रान्निनो च महिषस्ततीर चित्रं तस्मिन् देवी प्रसिद्ध परमा भक्तिरभाय सद्य विनाशस्य कोवति कुलानि विज्ञातमेत पुनर्यदस्मेत बलं सुविपुलं महिषासुरगते समस्ता जनपदेषु जना ज्ञानी तेषां तेषां ईशां सिंह च सिद्धजितं च कन्यासे वितात्मी येषां सदा भूदादा भक्तिपश्चिम धन्यानि देवी सकलानि सदर प्रतिदिनं सुकरोति प्रीति करोति स्वर्गं प्रयाति च ततो भक्ति प्रसादा लोक प्रयाति फलदाननि देवी तेन दुर्ग अस्मिता सुगीतिं जन्तो स्वस्थ अस्मिता मति मति शुभं दादासि दारिद्र्य दुःखभाय हारिणिका तदन्य सर्वोपकार कारणा सदा अर्चिता अविरत जगदुपेति सुखं तथा च कुर्वन्तो नाम नरका चिराय पाप संग्रामत मृत्यु अभिगम्य दिवं प्रयान्ति नते मन मयि तां मयि विनियांसि देवी दृष्ट्यैव किं न भक्ति प्रकोति दर्शन सर्वाश्रामेषु यत् हरियुनोषु सस्तं लोकान्तरान्ति रूपोऽपि ईशस्तु तं मतिर्भवति ते स्वीक्रियति साधु खडग प्रधानिक विस्फुरणोर् तथोग्रे शिलाग्रकान्ति निवेन्द्रेषु जन्यान्तरिवांशन्ति खण्डं यज्ञमानं कौल्यकान्तरिका देवी शमन्ता देवी शिलं स्वरूपं तथैतद्विति कुलमन्य इयं प्राक्मानं वैश्वके प्रकटित दयादेवमर्चनोपुमा भवति तेज रूपं च चतुर्भाय कार्ति आयुक्त अच्युत कृपा समय सुता च दिशा शैव देवी वदे रूपं त्रयापि त्रैलोक्यमेतदखिलं रिपुनास्मितातं त्वा समर्बुधानि ते अत्रि अप यथा रिपुगणाभ्यां त्यपास्मस्माकं मुदस्वारि भुवन् विमर्शे शूलं पाहि नो देवी पाहि कर्णं घण्टा सोन न पाहि कार्ण्यं प्रातः प्रतिजां चन्द्ररत्न दक्षिणे ब्राह्मणाथ श्लोके स्वाम्यानि यानि रूपाणि फलचिन्त्यन्ति यानि चाचाग्रन्थैरस्मान् खडगशुल्कदादं तानि चासानि त्वं जगत्फलकं रक्त सर्वदा विश्वास एवं दिव्य कुष्मो कुष्मोर्नन्दोद्भवै अशुतं गतं धातु तथा गन्धानि लेपने भक्त्या समस्त इष्ट दश द्वितीय दुबई दीपिका प्रावसादि समस्तान् प्रान्तान् देवी आदिवेतं सर्वे यद्मोद वाञ्छितं देवाञ्च भगवता कृतं सर्वं न किञ्चित् येषु यज्ञं निहितं शत्रु अस्माकं महिषासुर यदि चापि बलो देयस्तु अस्माकं शरीरं चिन्ता संशयं नो हिंसेता परमावद यस्य मर्त्य। हस्तो भण्डारादि क्षमता प्रसन्नत्वं भवता सर्वदा अम्बिके शिवाच इति तथा च देवे जगते रते तथा स्मना तथा भद्रकाली बहु भगवन्तानितानि वैक्य भूप सम्भूता समिता पुरा देवी जगत नष्टा गोविद्या समुद्भूता यथा भवत् बद्धदुष्टज्ञानं तस्मिन् विष्णुमये रक्षाणं च लोकानां देवानुपकानि तनि मया ख्यातं यत् यत् कथयामि ते। ओम श्री तत्।